चैतन्यम् शाश्वतम् शान्तम् व्योमातीतं निरञ्जनं नादबिन्दुकलातीतं तस्मै श्रीगुरवे नमः गुरवे, गुरवे सर्वलोकानां विषय जे भव रोगिनां निधये सर्व विद्यानां दक्षिणा मूर्तेय नमः वागर्थाविव संप्रुक्तौ वागर्थ प्रतिपत्तये जगत पितरौ वन्दे पार्वती परमेश्वरौ पञ्चानन तनुद्भूतान् पञ्चसूत्रकृतो वन्दे पञ्चाचार्यान् जगद्गुरोन् त्रैलोक्यसम्पदालेख्य समुल्लेखनभित्तये सच्चिदानन्दरूपाय शिवाय ब्रह्मणे नमः यामाहुः सर्वलोकानां प्रकृतिं शास्त्रपारगाः ताम् धर्मचारिणीं शम्भो प्रणमामि परां शिवाम् ओ देवीं वाचमजनयन्त देवाः तां विश्वरूपाः प्रसवो वदन्ति सा नो मन्द्रे शमोर्जन् दुहा तु यः शिवो नामरूपाभ्यां या देवी सर्वमङ्गला तयोः संस्मरणा पुंसाम् सर्वतो जय